अजय इत्यभियानान्तर्गतम् इस्रायेल देशात् भारतीयानां स्वदेशं प्रति आगमनं जायमानमस्ति। अस्मिन् क्रमे सद्य द्वितीय विमानम् इस्रायेल तेल अवीव विमानपत्तनस्थलात् आगतमस्ति। इस्रायेल सेना गतदिने गाजास्थले स्थानीयान्वीक्षणं प्रवर्तितवती। अन्वीक्षणस्य उद्देश्यं विलुप्तानां जनानाम् अन्वेषणमासीत्। इस्रायेल सेनापक्षतः गतदिने 11 लक्षं गाजावासिनः 24 होरावधौ एव उत्तरवर्ती गाजास्थलात् गन्तुं समयस्य परामर्शः। G20 संसदीयाध्यक्ष शिखर सम्मेलनस्य अद्य द्वितीयः अन्तिमः च दिवसः। सर्वसम्मत्या पारितम् अभवत् संयुक्त घोषणापत्रं। संसदीयाध्यक्ष शिखर सम्मेलनस्य आतिथ्याय भारतीय संसदः धन्यवादः ज्ञापितः। प्रधानमंत्री नरेंद्र मोदी अद्य मुंबई नगरे आयोजितायाः अन्ताराष्ट्रीय ओलंपिक समितेः सत्रस्य उद्घाटनं विधास्यति। सत्र खेल सम्बद्धानां हितधारकाणां मध्ये संवादाय अवसरप्रदानम्। आईसीसी विश्वचषक स्पर्धायां भारत-पाकिस्तान दलयोः अहमदाबाद नगरे अद्य मुख्य स्पर्धा। उभे दले अद्य स्पर्धां जेतुं करिष्यतः प्रयासम्। आर्कटिक ओपन बैडमिंटन क्रीडायाः उपान्त्यचक्रे पीवी सिन्धोः चीनस्य वांग झई इत्यनया सह स्पर्धा अद्य करिष्यति। ह्यः पूर्वोपान्त्यचक्रे वियतनामस्य थुय लिन्ह इत्यनया गुयेनं पराजितवती। अभिवादये, अहमस्मि नीतीश भारद्वाजः। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ताप्रसारणे। अथ वार्ताः। अजय इत्यभियानान्तर्गतम् इस्रायेल देशात् भारतीयानां स्वदेशं प्रति आगमनं जायमानमस्ति। अस्मिन् क्रमे अद्य द्वितीय विमानम् इस्रायेलस्य तेल अवीव विमानपत्तनस्थलात् सद्य एव आगतमस्ति। विदेशमन्त्री एस जयशंकरः सामाजिकसञ्चारपटले एक्स इत्यत्र लिखितवान् यत् ऑपरेशन अजय इत्यभियानान्तर्गतं भारतीयनागरिकान् स्वीकृत्य द्वितीयं विमानम् इस्रायेलस्य तेल अवीवतः प्रत्यगच्छत्। द्वितीयचरणे आहत्य 35,200 भारतीयाः नागरिकाः आगताः। इतः पूर्वं 12,200 भारतीयान् स्वीकृत्य एयर इंडिया इत्यस्य प्रथमं विशेषविमानं ह्यः नवदिल्लीं प्राप्तवत्। इस्रायेल हमास मध्ये प्रवर्तमानस्य संघर्षस्य अद्य 8मं दिनमस्ति। इस्रायेल सेना द्वारा परिपुष्टं गतं यत् तदीया सेना गतदिने गाजास्थले स्थानीयान्वीक्षणं प्रवर्तितवती। अन्वीक्षणस्य उद्देश्यं विलुप्तानां जनानाम् अन्वेषणमासीत्। इस्रायेल सेना उक्तवती यत् गाजास्थले न्यूनातिन्यूनं 20,100 जनाः बन्दीकृताः सन्ति। अत्रान्तरे इस्रायेल सेना गतदिने 11 लक्षं गाजावासिभ्यः 24 होरावधौ एव उत्तरवर्ती गाजास्थलात् गन्तुं परामर्शं प्रदत्तवती। अत्रान्तरे संयुक्तराष्ट्रेण कथितं यत् इस्रायेल देशस्य परामर्शात् प्राक् एव गाजातः 4 लक्षमितानां फिलिस्तीनवासीनां पलायनं सञ्जातमासीत्। ध्येयं यत् इस्रायेल सेनया वायवीय आक्रमणेन हमास शासितं गाजापट्टीस्थलं विनष्टम्, अथ भोजन इंधन विद्युदापूर्ति च अवरुद्धा। ध्येयं यत् अक्टोबर मासस्य 7मे दिनाङ्के हमास द्वारा एकम् अप्रत्याशितम् आक्रमणं दुरापादितं गतम्। तदनन्तरम् इस्रायेल हमास युद्धे पक्षद्वयस्य आहत्य प्रायः 28,000 जनाः निधनं गताः। इस्रायेल देशस्य प्रधानमन्त्री बेंजामिन् नेतन्याहुः इत्येषः हमासस्य उन्मूलनाय सङ्कल्पं कृतवान्। इस्रायेल देशस्य सेना गाजापट्टीमालक्ष्य भूस्थलीयाक्रमणार्थं सज्जतां समाचरति। अत्रान्तरे नेतन्याहु इत्येषः शुक्रवासरे राष्ट्रीयस्तरे प्रसारिते एकस्मिन् सम्बोधने उक्तवान् यत् हमास आतङ्किनः विरोधे इस्रायेल देशस्य सप्ताहं यावत् प्रवर्तमानस्य प्रत्युत्तरात्मकस्य कार्याचरणस्य एषः आरम्भिककालः अस्ति। नेतन्याहु इत्येषः एकस्मिन् संक्षिप्ते वक्तव्ये उक्तवान् यत् वयं हमास आतङ्किनां विनाशं करिष्यामः। सममेव सः उक्तवान् यत् इस्रायेल देशः एतस्मै विनाशाभियानाय साम्प्रतं यावत् व्यापकम् अन्ताराष्ट्रियं समर्थनं प्राप्तवान्।
संयुक्तराष्ट्रमहासचिवः एंटोनियो गुटेरेस इत्येषः पत्रकारान् सम्बोधितवान्। स उक्तवान् यत् गाजा स्थितिः भयावहा जायमाना अस्ति। प्रभावितजनानां पीडनम् अल्पं करणार्थम् उपायेषु विचारयति इत्यपि सः कथितवान्। तदर्थं सः क्षेत्रीयैः नेतृभिः सह अनारतं सम्पर्कं साधयति। इतोपि गुटेरेस इत्येषः कथितवान् यत् गाजास्थले तत्कालप्रभावेण मानवीयसहायतानुगुणं भोजनेन्धनादिकस्य आपूर्तेः आवश्यकता अस्ति। संयुक्तराज्यामेरिकायाः राष्ट्रपतिः जो बाइडेन इत्येषः फिलाडेल्फिया इत्यत्र पत्रकारान् सम्बोधयन् उक्तवान् यत् गाजास्थले प्रवर्तमानं मानवीयं सङ्कटं सः प्राथमिकतात्वेन सन्धारयति। सः कथितवान् यत् हमास द्वारा इस्राएल देशं विरुध्य कृते आक्रमणे बन्दीकृताः अमेरिकावासिनः स्वदेशे प्रत्यानेतुं संयुक्तराज्यामेरिका प्रतिबद्धमस्ति। तत्रैव समेधनार्थम् इस्राएल मिस्र जॉर्डन देशानाम् अथ अन्येषाम् अरब देशानां प्रशासनैः संयुक्तराष्ट्रेण च सह वयं साक्षात् सम्पर्कं सन्धारयामः। न्यूयॉर्क नगरे फिलिस्तीन समर्थने सहस्राधिकं प्रदर्शनकारिणः प्रदर्शनं कृतवन्तः। संयुक्तराज्यामेरिकीयेन विधिप्रवर्तनाभिकरणेन यहूदी मुस्लिम इति समुदायद्वयस्य सुरक्षायै शुक्रवासरे सुरक्षोपायाः समेधिताः। तत्र मैनहट्टन स्थले टाइम्स स्क्वायर इत्येतं निकषा प्रभूतसंख्यायां प्रदर्शनकारिणः एकत्रिताः जाताः। फिलिस्तीनस्य स्वतन्त्रतां याचितवन्तः अथ इस्राएल देशस्य प्रधानमन्त्रिणः बेंजामिन नेतन्याहू इत्यस्य निन्दां कृतवन्तः। G20 संसदीयाध्यक्ष शिखर सम्मेलनस्य अद्य द्वितीयः अन्तिमः च दिवसः अस्ति। G20 संसदानां पीठासीनाधिकारिभिः आमन्त्रितदेशैः च सम्मेलनस्य प्रथमदिवसे सर्वसम्मत्या एकस्मिन् संयुक्तवक्तव्ये सहमतिः व्यक्ता। संयुक्तवक्तव्ये कथितम् आसीत् यत् G20 प्रक्रियायां संसदस्तरे सर्वेपि देशाः सम्मिल्य प्रभावपूर्णं सार्थकयोगदानाय प्रतिबद्धतां व्यक्तवन्तः। पीठासीनाधिकारिभिः नवमस्य G20 संसदीयाध्यक्ष शिखर सम्मेलनस्य आतिथ्याय भारतीय संसदः धन्यवादः ज्ञापितः। तैः प्राशासनिककार्येषु निर्णयेषु जनानां सहभागितायाः स्वीय प्राचीनपरम्परानुरूपं संसदः नूतनभवनोद्घाटने भारताय शुभकामनाः प्रदत्ताः। पीठासीनाधिकारिणः लोकसभायां राज्यविधानसभासु महिलानाम् आरक्षणार्थं नारीशक्तिवन्दनाधिनियमपरे निर्णये अपि भारतसंसदे शुभकामनाः प्रदत्तवन्तः। नवदिल्ल्यां नवमे G20 संसदीयाध्यक्ष शिखर सम्मेलने सर्वेपि अध्यक्षाः ह्यः संसद्भवन परिसरे राष्ट्रपित्रे महात्मा गान्धिने पुष्पाञ्जलिम् अर्पितवन्तः। प्रधानमंत्री नरेंद्र मोदी अद्य मुंबई नगरस्य जियो वर्ल्ड सेंटर इत्यत्र आयोजितायाः अन्ताराष्ट्रिय ओलंपिक समितेः 140-तमस्य सत्रस्य उद्घाटनं विधास्यति। IOC इति अन्ताराष्ट्रिय ओलंपिक समितेः सत्रम् अन्ताराष्ट्रिय ओलंपिक समितेः सदस्यानाम् एकं महत्वपूर्णम् उपवेशनमस्ति, यत्र ओलंपिक खेलासु भविष्यसम्बद्धाः महत्वपूर्णाः निर्णयाः विधीयन्ते। भारतं तावत् द्वितीयं वारम् अथ प्रायः 40 वर्षाणाम् अनन्तरम् अन्ताराष्ट्रिय ओलंपिक समितेः सत्रस्य अध्यक्षतां समाचरति। इतः पूर्वम् IOC इत्येतस्याः अन्ताराष्ट्रिय ओलंपिक समितेः 86तमं सत्रं गतशताब्द्याः 63तमे वर्षे नवदिल्ल्याम् आयोजितमासीत्। भारते आयोजयिष्यमाणस्य IOC सत्रस्य एतत् सत्रं वैश्विकसहयोगसमेधनस्य खेलासु उत्कृष्टतायाः, उत्सवायोजनस्य, मैत्री सम्मानोत्कृष्टतायाः च ओलंपिक खेलादर्शानाम् अग्रे वर्धनार्थं देशस्य समर्पणप्रतीकत्वेन अस्ति। अत्र सत्रे अन्ताराष्ट्रिय ओलंपिक समितेः अध्यक्षः थॉमस बाख इत्येषः IOC इत्येतस्य अन्यैः सदस्यैः सममेव भारतीयखेलजगतः प्रमुखाः, भारतीय ओलंपिक संघस्य अथ विभिन्न खेलमहासंघानां प्रतिनिधयः प्रतिभागितां समाचरेयुः।
अधुना अल्पविरामस्य अनन्तरं पुनः मिलामः डीडी न्यूज़ वाहिन्यामेव। मैं क्या जी सब जानते हैं, जहां दिखे मारियो, अपना समझ के खा लियो। पुनरपि स्वागतम्। केन्द्रीय वित्तमन्त्री पदासीना निर्मला सीतारमणः मोरोक्को देशस्य माराकेचस्थले आयोजितस्य चतुर्थ G20 समूहस्य वित्तमन्त्रिणां केन्द्रीय बैंक अध्यक्षाणां च मन्त्रणायाः अध्यक्षतां कृतवती। उपवेशनस्य अनन्तरं निर्मला सीतारमणः गतदिने वार्ताहरान् सम्बोधितवती। अत्रान्तरे भारतीय रिजर्व बैंकस्य अध्यक्षः शक्तिकान्तदासः अपि उपस्थितः आसीत्। वार्ताहरान् सम्बोधयन्ती वित्तमन्त्रिपदासीना निर्मला सीतारमणः उक्तवती यत् भारतस्य G20 समूहस्य अध्यक्षताकाले फाइनेंस ट्रैक इत्यत्र बहुपक्षीय विकासवित्तकोषाणां सुदृढीकरणं समेत्य 7 प्रमुखाः उपलब्धयः आसन्। ICC विश्वचषकस्पर्धायाम् अद्य भारत-पाकिस्तान-दलयोः मध्ये अहमदाबादनगरस्य नरेन्द्रमोदी क्रीडाङ्गणे स्पर्धा भविष्यति। दलद्वयमपि स्पर्धां जेतुं प्रयासं करिष्यति। तत्रैव ICC विश्वचषके न्यूजीलैण्ड-दलेन अनारतं तृतीयवारं विजयः प्राप्तः। गतदिने क्रीडिते द्वन्द्वे न्यूजीलैण्ड-दलेन बाङ्ग्लादेशदलं 8 क्रीडकानां हानिपुरस्सरं पराजितमासीत्। आर्कटिक ओपन बैडमिंटन क्रीडायाः उपान्त्यचक्रे PV सिन्धोः चीनस्य वाङ्ग् झी इत्यनया सह अद्य स्पर्धा करिष्यति। यः क्रीडिते पूर्वोपान्त्यचक्रीये द्वन्द्वे वियतनामस्य थुय लिन इत्यनया गुयेनं पराजितवती। प्रिय वीक्षकाः, वार्तावली कार्यक्रमस्य अभिनवाङ्कस्य प्रसारणम् अद्य शनिवासरे सायं 6:30 भविष्यति। अस्य च पुनः प्रसारणं रविवासरे प्रातः 7:30 भविष्यति। अहो सुमनसां प्रीते वामदक्षिणयोः समा। नागेन्द्रहाराय त्रिलोचनाय भस्माङ्गरागाय माहेश्वराय सागरहा कियान् सुन्दरहा रेखा क्षितिजस्य वार्ता संस्करणमेतत् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।